ददतमुरगकक्ष्यं चन्द्रचूडं त्रिनेत्रं विद्रुतविविधभूषं दक्षिणामूर्तिमीडे। ॐ मुद्रां भद्रार्धदात्रीं सपरशुहरिणं बाहुभिर्बाहुमेकं जान्वासक्तं दधानो भुजगबिलसमाबद्धकक्ष्यो वटादः आसीनच्छन्द्रखण्डप्रतिघटितजटाक्षीरगौरस्त्रिनेत्रो दद्यादाद्यशुकाद्यैर्मुनिभिरभिवृतो भावशुद्धिं भवो नः। ॐ भस्मव्यापाण्डुराङ्गस्य शिशकलधरो ज्ञानमुद्राक्षमाला वीणापुस्तैर्विराजित्करकमलधरो योगपट्टाभिरामः व्याख्यापीठे निषन्नो मुनिवरनिकरै सेव्यमानः प्रसन्नः सव्यालः कृत्तिवासः सततमवतु नो दक्षिणामूर्तिरीशः। ॐ वीणां करैः पुस्तकमक्षमालां बिभ्राणमभ्राभगलं वराढ्यं फणीन्द्रकक्ष्यं मुनिभिः शुकाद्यै सेव्यं वटादः कृतनीडमीडे। ॐ मुद्रापुस्तकवह्निनागविलसद्बाहुं प्रसन्नाननं मुक्ताहारविभूषणं शशिकलाभास्वत्किरीटोज्ज्वलम् अज्ञानापहमादिमादिमगिरामर्थं भवानीपतिं न्यग्रोदान्तनिवासिनं परगुरुं ध्यायाम्यभीष्टाप्तये। योगीन्द्रहृदयाम्भोजनिषन्नमपवर्गदं नमामि दक्षिणामूर्तिं प्रणवात्मस्वरूपिणम्। ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्यासम्प्रदायकर्तृभ्यो वंशऋषिभ्यो महद्भ्यो नमो गुरुभ्यः। ॐ नमः श्रुतिशिरः पद्मषण्डमार्ताण्डमूर्तये बादरायणसंज्ञाय मुनये शिववेश्मने। ॐ नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। ॐ हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे। ॐ इति षोडशकं नाम्नां कलिकल्मषनाशनं नातः परतरोपाय सर्ववेदेषु दृश्यते। ॐ हरेर्नाम हरेर्नामैव केवलं कलो नास्त्येव गतिरन्यथा। ॐ शिवनामैव संसारमहारोगैकशामकं नान्यः संसाररोगस्य शामकं दृश्यते मया। ॐ वृत्तिहीनं मनः कृत्वा क्षेत्रज्ञं परमात्मनि एकीकृत्य विमुच्येत योगोऽयं मुख्य उच्यते। ॐ
यदा सर्वाणि भूतानि समाधिस्थो न पश्यति एकीभूतपरेणासौ तदा भवति केवलः। ॐ देहाभिमानपाशेन चिरं बद्धोऽसि पुत्रक बोधोऽहं ज्ञानखड्गेन तन्निकृत्य सुखी भव। सर्वभूतेषु चात्मानं सर्वभूतानि चात्मनि समं पश्यन्नात्मयासि स्वाराज्यमधिगच्छति। ॐ यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति। ॐ सर्वेऽत्र सुखिनः सन्तु सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखमाप्नुयात्। ॐ सर्वेषां स्वस्तिर्भवतु। ॐ सर्वेषां शान्तिर्भवतु। ॐ सर्वेषां पूर्णं भवतु। ॐ शान्तिः शान्तिः शान्तिः। शम्भो शिव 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 शम्भो शिव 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 नारायण नारायण नारायण। ॐ नारायणं पद्मभुवं वसिष्ठं शक्तितापसं पराशरं च तत्पुत्रं व्यासं वेदाब्जभास्करम् ॐ विरक्तं श्रीशुकं देवं ज्ञानवैराग्यरूपिणं गौडपादं च गोविन्दं योगीन्द्रं ज्ञानिनां वरम् ॐ तच्छिष्यं शङ्कराचार्यम् अद्वैतस्थापकं गुरुं तच्छिष्यान् पद्मपादादीन् श्रौततत्त्वार्थबोधकान् ॐ असङ्गानन्दगुर्वादीन् अस्मद्गुरुवरान् परान् संभिन्नाज्ञानतमसो वन्दे ज्ञानप्रदायिनः। ॐ श्रीनारायणगुर्वाद्यां शिवलिङ्गार्यमध्यमाम् असङ्गानन्दपर्यन्तां वन्दे गुरुपरम्पराम्। ॐ श्रीकृष्णपरब्रह्मणे नमः। ॐ संसारसागरं घोरं तर्तुमिच्छति यो नरः गीतानागं समासाद्य पारं याति सुखेन सह। ॐ गीताकल्पतरुं भजे भगवता कृष्णेन संरोपितं वेदव्यासविवर्धितं श्रुतिशिरोबीजं प्रबोधाङ्कुरं नानाशास्त्ररहस्यशाखं हरतिक्षान्तिप्रवालाङ्कितं
कृष्णाङ्घ्रिद्वयभक्तिपुष्पसुरभिं मोक्षप्रदं ज्ञानिनाम् ॐ कृष्णं कमलपत्राक्षं पुण्यश्रवणकीर्तनं वासुदेवं जगद्योनिं नौमि नारायणं हरिम् ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीम् ॐ मलनिर्मोचनं पुंसां जलस्नानं दिने दिने सकृद्गीताम्भसि स्नानं संसारमलमोचनम् ॐ नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। ॐ अस्य श्रीभगवद्गीताशास्त्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्ठुच्छन्दः श्रीकृष्णपरमात्मा देवता असोच्यानन्वशोचस्त्वमिति बीजं सर्वधर्मान् परित्यज्य मामेकं शरणं व्रजेति सिक्तिः अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचैति कीलकं मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसीति कवचं किरीटिनं गदिनं चक्रहस्तमित्यस्त्रम् अनादिमध्यान्तमनन्तवीर्यमिति ध्यानं ज्ञानयज्ञेन भगवदाराधनार्थे श्रीकृष्णपरमात्मप्रीत्यर्थे गीतापारायणे जपे विनियोगः।